हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः आमीलिताक्षम् अधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषम् अनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः बाह्वन्तरे मधुजितश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारेः धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत् तदिह मन्थरमीक्षणार्थम् मन्दालसं च मकरालय कन्यकायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशं निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदर सहोदरमिन्दिरायाः इष्टाविशिष्टमतयोऽपि यया दयार्द्रदृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदर दीप्तिरिष्टाम् पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म घर्ममपनीय चिराय दूरम् नारायण प्रणयिनी नयनाम्बुवाहः गीर्देवदेति गरुडध्वज सुन्दरीति शाकम्भरीति शशिशेखर वल्लभेति सृष्टिस्थिति प्रलय केलिषु संस्थितायै तस्यै नमस्त्रिभुवनैक गुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्म फलप्रसूत्यै रत्यै नमोऽस्तु रमणीय गुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै
नमोऽस्तु नारायण वल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु शार्ङ्गायुधवल्लभायै नमोऽस्तु देवी भृगुनन्दनायै नमोऽस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्मी कमलालयायै नमोऽस्तु दामोदर वल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु बुद्धि भुवन प्रसूत्यै नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मज वल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरितोद्धरणोद्यतानि मामेव मातरनिशौ कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवळतमां शुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यं भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् दिग्हस्तिभिः कनककुम्भमुखावसृष्टस्वर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीम् अशेषलोकाधिनाथ गृहिणीम् अमृताब्धिपुत्रीम् कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम् अकिञ्चनानां प्रथमं पात्रम् अकृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिरमूभिरल्वघम् त्रयीमयीं त्रिभुवनमातरं रमाम् गुणाधिका गुरुतर भाग्यभागिनः भवन्ति ते भुवि बुध भाविताशयाः अधरं मधुरं वदनं मधुरम् नयनं मधुरं हसितं मधुरम् हृदयं मधुरं गमनं मधुरं मधुराधिपतेरखिलं मधुरम् अधरं मधुरं वदनं मधुरं नयनं मधुरं हसितं मधुरम् अधरं मधुरं वदनं मधुरं
नयनं मधुरं हसितं मधुरं हृदयं मधुरं गमनं मधुरं मथुराधिपतेरखिलं मधुरं वचनं मधुरं चरितं मधुरं वसनं मधुरं वलितं मधुरं वचनं मधुरं चरितं मधुरं वसनं मधुरं वलितं मधुरं चलितं मधुरं भ्रमितं मधुरं मथुराधिपतेरखिलं मधुरं वेणुर्मधुरो रेणुर्मधुरः पाणिर्मधुरः पादौ मधुरं वेणुर्मधुरो रेणुर्मधुरः पाणिर्मधुरः पादौ मधुरं नृत्यं मधुरं सख्यं मधुरं मथुराधिपतेरखिलं मधुरं गीतं मधुरं पीतं मधुरं भुक्तं मधुरं सुप्तं मधुरं गीतं मधुरं पीतं मधुरं भुक्तं मधुरं सुप्तं मधुरं रूपं मधुरं तिलकं मधुरं मथुराधिपतेरखिलं मधुरं कर्णं मधुरं तरणं मधुरं हरणं मधुरं स्मरणं मधुरं कर्णं मधुरं तरणं मधुरं हरणं मधुरं स्मरणं मधुरं वमितं मधुरं शमितं मधुरं मथुराधिपतेरखिलं मधुरं कुञ्जा मधुरा माला मधुरा यमुना मधुरा वीची मधुरा कुञ्जा मधुरा माला मधुरा यमुना मधुरा वीची मधुरा सलिलं मधुरं कमलं मधुरं मथुराधिपतेरखिलं मधुरं गोपी मधुरा लीला मधुरा युक्तं मधुरं मुक्तं मधुरं गोपी मधुरा लीला मधुरा युक्तं मधुरं मुक्तं मधुरं दृष्टं मधुरं शिष्टं मधुरं मथुराधिपतेरखिलं मधुरं गोपा मधुरा गावो मधुरा यष्टिर्मधुरा सृष्टिर्मधुरा गोपा मधुरा गावो मधुरा यष्टिर्मधुरा सृष्टिर्मधुरा दलितं मधुरं फलितं मधुरं मथुराधिपतेरखिलं मधुरं मथुराधिपतेरखिलं मधुरं मथुराधिपतेरखिलं मधुरम् कामाक्षि देव्यम्ब तवार्द्रदृष्ट्या मूकस्वयं ककविर्यथासीत् तथा कुरु त्वं परमेश जाये त्वत्पादमूले प्रणतं दयार्द्रे उत्तिष्ठोत्तिष्ठ वरदे उत्तिष्ठ जगदीश्वरे उत्तिष्ठ जगदाधारे त्रैलोक्यं मङ्गलं कुरु
शृणोषि कश्चिद्ध्वनिरुत्थितोऽयम् मृदङ्गभेरीपटहानकानाम् वेदध्वनिं शिक्षितभूसुराणाम् शृणोषि भद्रे कुरु सुप्रभातम् शृणोषि भद्रे ननु शङ्खघोषम् वैताళिकानाम् मधुरम् च गानम् शृणोषि मातप्पिककुक्कुटानाम् ध्वनिम् प्रभाते कुरु सुप्रभातम् मातर्निरीक्ष्य वदनम् भगवान् शशाङ्को लज्जान्वितः स्वयमहो निलयम् प्रविष्टः द्रष्टुम् त्वदीयवदनम् भगवान् दिनेशो ह्यायाति देवि सदनम् कुरु सुप्रभातम् पश्याम्ब केचिद्धृतपूर्णकुम्भाः केचिद्दयार्द्रे धृतपुष्पमालाः काचिच्छुभाङ्ग्याननुवाद्य हस्ताः तिष्ठन्ति तेषाम् कुरु सुप्रभातम् भेरी मृदङ्गपणवानकवाद्यहस्ताः स्तोतुम् महेशदयिते स्तुतिपाठकास्त्वा तिष्ठन्ति देवि समयम् तव काङ्क्षमाणा ह्युत्तिष्ठ दिव्यशयनात् कुरु सुप्रभातम् मातर्निरीक्ष्य वदनम् भगवान् त्वदीयम् नैवोत्थितः शशिधिया शयितस्तवाङ्के सम्बोधयाशु गिरिजे विमलम् प्रभातम् जातम् महेशदयिते कुरु सुप्रभातम् अन्तश्चरन्त्यास्तव भूषणानाम् झल् झल् ध्वनिम् नूपुरकङ्कणानाम् श्रुत्वा प्रभाते तव दर्शनार्थी द्वारि स्थितोऽहम् कुरु सुप्रभातम् वाणी पुस्तकमम्बिके गिरिसुते पद्मानि पद्मासना रम्भा त्वम् वरडम्बरम् गिरिसुता गङ्गा च गङ्गाजलम् काळी ताळयुगम् मृदङ्गयुगलम् वृन्दा च नन्दा तथा नीला निर्मल दर्पण धृतवती तासाम् प्रभातम् शुभम् उत्थाय देवि शयनात् भगवान् पुरारिः स्नातुम् प्रयाति गिरिजे सुरलोकनद्याम् नैको हि गन्तुमनघे रमते दयार्द्रे ह्युत्तिष्ठ देवि शयनात् कुरु सुप्रभातम् पश्याम्ब केचित् फलपुष्पहस्ताः केचित् पुराणानि पठन्ति मातः पठन्ति वेदान् भगवस्तवाग्रे तेषाम् जनानाम् कुरु सुप्रभातम् लावण्यशेवधिमवेक्ष्य चिरम् त्वदीयम् कन्दर्पदर्पदलनोऽपि वशङ्गतस्ते कामारिचुम्बित कपोलयुगम् त्वदीयम् द्रष्टु स्थिताः वयमये कुरु सुप्रभातम् गाङ्गेयतोऽयमवगाह्य मुनीश्वरास्त्वाम् गङ्गाजलै स्नपयितुम् बहवो घटांश्च धृत्वा शिरस्सु भवतीमभिकाङ्क्षमाणाः द्वारि स्थिता हि वरदे कुरु सुप्रभातम् मन्दारकुन्दकुसुमैरपि जातिपुष्पैः मालाकृता विरचितानि मनोहराणि माल्यानि दिव्यपदयोरपि दातुमम्ब तिष्ठन्ति देवि मुनयः कुरु सुप्रभातम् काञ्चीकलापपरिरम्भनितम्बबिम्बम् काश्मीरचन्दन विलेपितकण्ठदेशम् कामेशचुम्बितकपालमुदारनासाम् द्रष्टु स्थिताः वयमये कुरु सुप्रभातम् मन्दस्मितम् विमलचारु विशालनेत्रम्
कण्ठस्थलम् कमलकोमलगर्भगौरम् चक्राङ्कितम् च युगलम् पदयोर्मृगाक्षी द्रष्टुं स्थिताः वयमये कुरु सुप्रभातम् मन्दस्मितम् त्रिपुरनाशकरम् पुरारेः कामेश्वर प्रणयकोपहरम् स्मितम् ते मन्दस्मितम् विपुलहासमवेक्षितुम् ते मातस्थिताः वयमये कुरु सुप्रभातम् माता शिशूनाम् परिरक्षणार्थम् न चैव निद्रावशमेति लोके मातात्रयाणाम् जगताम् गतिस्त्वम् सदा विनिद्रा कुरु सुप्रभातम् मातर्मुरारिकमलासनवन्दिताङ्घ्याः हृद्यानि दिव्यमधुराणि मनोहराणि श्रोतुम् तवाम्बवचनानि शुभप्रदानि द्वारि स्थिताः वयमये कुरु सुप्रभातम् दिगम्बरो ब्रह्मकपालपाणिः विकीर्णकेशफणिवेष्टिताङ्गः तथापि मातस्तव देवि सङ्गात् महेश्वरो भूत्कुरु सुप्रभातम् अयि तु जननि दत्तस्तन्यपानेन देवी द्रविडशिशुरभूद्वैज्ञानसम्बन्धमूर्तिः द्रविडतनय भुक्त क्षीरशेषम् भवानी वितरसि यदि मातः सुप्रभातम् भवेन्मे जननि तव कुमारस्तन्यपानप्रभावात् शिशुरपि तव भर्तुः कर्णमूले भवानी प्रणवपदविशेषम् बोधयामास देवी यदि मयि च कृपाते सुप्रभातम् भवेन्मे त्वम् विश्वनाथस्य विशालनेत्रा हालास्यनाथस्य नु मीननेत्रा एकाम्रनाथस्य नु कामनेत्रा कामेशजाये कुरु सुप्रभातम् श्रीचन्द्रशेखर गुरुर्भगवान् शरण्ये श्रीचन्द्रशेखर गुरुर्भगवान् शरण्ये श्रीचन्द्रशेखर गुरुर्भगवान् शरण्ये त्वत्पादभक्तिभरितफलपुष्पपाणिः एकाम्रनाथ दयिते तव दर्शनार्थी तिष्ठत्ययं यतिवरो मम सुप्रभातम् एकाम्रनाथ दयिते ननु कामपीठे सम्पूजितासि वरदे गुरुशङ्करेण श्रीशङ्करादिगुरुवर्य समर्चिताङ्घ्रिम् द्रष्टुं स्थिताः वयमये कुरु सुप्रभातम् दुरितशमनदक्षौ मृत्युसन्त्रासदक्षौ चरणमुपगतानाम् मुक्तिदौ ज्ञानदौतौ अभयवरदहस्तौ द्रष्टुमम्बस्थितोऽहम् त्रिपुरदळनजाये सुप्रभातम् ममार्ये मातस्त्वदीयचरणं हरिपद्मजाद्यैः वन्द्यम् रथाङ्गसरसीरुहशङ्खचिह्नम् द्रष्टुम् च योगिजनमानसराजहंसौ द्वारि स्थितोऽस्मि वरदे कुरु सुप्रभातम् पश्यन्तु केचिद्वदनम् त्वदीयम् स्तुवन्तु कल्याणगुणांस्तवान्ये नमन्तु पादाब्जयुगम् त्वदीयाः द्वारि स्थितानाम् कुरु सुप्रभातम् केचित् सुमेरोः शिखरेति तुङ्गे केचिद्मणिद्वीपवरे विशाले पश्यन्तु केचित् त्वमृदाब्धिमध्ये पश्याम्यहम् त्वामिह सुप्रभातम् शम्भोर्वामाङ्कसंस्थाम् शशिनिभवदनाम् नीलपद्मायताक्षी
श्यामाङ्गाम् चारुहासाम् निबिडतरकुचा पक्वबिम्बाधरोष्टीम् कामाक्षीम् कामदात्रीम् कुटिलकचभराम् भूषणैर्भूषिताङ्गीम् पश्यामः सुप्रभाते प्रणतजनिमताम् अद्य नः सुप्रभातम् कामप्रदा कल्पतरुर्विभासि नान्या गतिर्मे ननु चातकोऽहम् वर्षस्य मोघः कनकाम्बुधाराः काश्चित्तु धाराः मयि कल्पयाशु त्रिलोचनप्रियाम् वन्दे वन्दे त्रिपुरसुन्दरीम् त्रिलोकनायिकाम् वन्दे सुप्रभातम् ममाम्बिके कामाक्षि देव्यम्ब तवार्धदृष्ट्या कृतम् मयेदम् खलु सुप्रभातम् सद्य फलम् मे सुखमम्ब लब्ध्वम् तथा च मे दुःखदशा गता हि